अक्षरसमाम्नायमधिगम्य महेश्वरात् तत्समं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रोत्रारन्ते च नैर्गुण्यैर्महर्षिभिरहद्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। इदानीं नन्दिगृहीपचादिभ्यो लिण्यचः इति सूत्रे एकं वार्तिकमस्ति। रपि लपि चरि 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 पतिवादीनां वा द्वित्वम् अचि आङ् अभ्यासस्य चेति वक्तव्यम्। रपि लपि चरि चलि चरि चलि पति आदेन द्वित्वम् अचि आङ् अचि आच् अचि आक् अभ्यासस्य इति वक्तव्यम् इति वार्तिकम्। चत्वारः धातवः अत्र वार्तिके निर्दिष्टाः सन्ति। चरि चलि पति वदि इति। चरगतौ चलगतौ पतिलृगतौ एवं वदव्यक्तायां वाचि चत्वारः धातवः सन्ति। एतेषां चतुर्णां धातूनां द्वित्वं भवति। अच् प्रत्ययः भवति। अच् प्रत्ययेन सह आक् इति आगमः भवति। अभ्यासस्य विकल्पेन द्वित्वं। विकल्पेन अच्युतो नित्यम् अचि सति द्वित्वं विकल्पेन भवति। विकल्पे सति अभ्यासस्य आक् इति आगमः भवति इति अस्य वार्तिकस्य अर्थः। चराचरः इति रूपं साधनीयमस्ति। चरगतौ अच् प्रत्ययः। अच् प्रत्ययस्तु तेन नन्दिगृहीपचादिभ्यो लुण्यचः इति सूत्रेण अच् प्रत्ययः। चर् अच् चर् अ इति स्थिते चरि चलि पतिवादीनां द्वित्वम् अचि आक्यभ्यासस्य इति वक्तव्यम् इति वार्तिकेन अभ्यासस्य द्वित्वं भवति। वार्तिकेन द्वित्वं भवति। चर् चर् अ इति जातम्। इदानीं यत्र धातोः द्वित्वं भवति तत्र पूर्वधातुभागस्य अभ्याससंज्ञा भवति। चर् चर् अ इति अस्ति। प्रथमचर् इति चर् भागस्य अभ्याससंज्ञा भवति। अवगतं? पूर्वोऽभ्यासः इति सूत्रम्। अभ्याससंज्ञायां हलादिशेषः इत्यनेन आदिः हल् शिष्यते अन्ये हलो लुप्यन्ते इति रेफस्य लोपः प्राप्तः। लोपे प्राप्ते अभ्यासस्य आक् इति आगमः। आक् कित्वात् आद्यन्तौ टकितौ इत्यनेन तस्य अन्तावयवः भवति। चर् आ चरा चर् आ चरा चरा सुबन्तप्रक्रियायां चराचरः। यद्यपि चर् चर् अ इत्यवस्थायां पूर्वोऽभ्यासः इत्यनेन अभ्याससंज्ञायां हलादिशेषः इत्यनेन रेफस्य लोपः प्राप्तः। रेफस्य लोपे प्राप्ते इदानीम् आग् आगमः विधीयते। यद्यपि आग् लोपः यदि इष्टः तर्हि आगागमस्य वक्तव्यस्य आवश्यकता नास्ति। लोपे सति च इति भवति खलु। इदानीं
इद लोपे सति आक् इति आगमे चा इति भवति चाचरः इति निष्ठं रूपं स्यात् अपि च आगागमस्यापि आवश्यकता नास्ति अक् इत्येव वक्तुं शक्यते कुतः अभ्यासस्य लोपे च अक् आ इदानीम् अतो गुणे इति प्राप्नोति किन्तु अक् इति विधानसामर्थ्यात् अतो गुणे इति पररूपं न भवति सवर्णदीर्घ एव भवति इति वक्तुं शक्यते अतः अत्र आगागमविधानसामर्थ्यात् किं लोपः न भवति इति वक्तव्यं तेन चराचरः इति रूपं सिद्धम् एवमेव चलाचलः चल अच् चल अ चल चल अ चल आक आ चल अ चलाचलः एवमेव पतापतः पतति इति पतापतः प्रयोगाः कथं सन्ति इति सुन्दराः प्रयोगाः एते अर्थः कः पतति इत्येव पतति इति पतापतः कर्तरि एव प्रत्ययः एवमेव वदति इति वदावदः वदावदः इति अग्रे एतद्वार्तिकं समाप्तं वार्तिकान्तरम् आरभ्यते हन्तेः घत्वञ्च इति वा हन्तेर्घत्वञ्च घनाघनः इति रूपं साधनीयमस्ति तद्रूपसाधनाय इदानीम् उपक्रमः क्रियते हन धातुः नन्दिगृहीपचादिभ्यो लुणिन्यचः इति सूत्रेण अच् प्रत्ययः हन अच् इति अस्ति इदानीं हन्तेर्घत्वञ्च इति एकं वार्तिकमस्ति पूर्ववार्तिकात् चेरि चलि पतिवदीनां द्वित्वम् अचि आक्यभ्यासस्य इति वक्तव्यम् इति वार्तिकात् आक् इति अनुवर्तते द्वित्वम् इति अनुवर्तते अभ्यासस्य इति च अनुवर्तते हन धातोः अचि द्वित्वं हन हन आ इदानीम् आक् इति आगमः हन आ हन आ हना हन अ इति जातम् इदानीम् इदं वार्तिकं किं हन्तेर्घत्वञ्च हन्तेः घत्वं कस्य भवति अभ्यासस्य भवति घना घन् इति अस्ति खलु अत्र घना इत्यस्य अभ्याससंज्ञा पूर्वाभ्यासः इत्यनेन अभ्याससंज्ञा अभ्यासस्य घत्वं भवति कस्य अभ्यासस्य हकारस्य घत्वं भवति कः भवति घोषवतो नादवतो महाप्राणस्य संवृतकण्ठस्य तादृशो वर्गचतुर्थः भवति घना इति जातम् तदनन्तरं हन् इति यः भागः वर्तते अभ्यासः परे तत्र यः हकारः अस्ति तस्य अभ्यासाच्च इति एकं सूत्रमस्ति अभ्यासात् परस्य हन्तेर्हस्य कुत्वं स्यात् इति अभ्यासात् परे विद्यमानस्य हन्तेः हकारस्य हनधातोः हकारस्य कुत्वं भवति अत्रापि घोषवतो नादवतो महाप्राणस्य संवृतकण्ठस्य तादृशो वर्गचतुर्थः अत्र बाह्यप्रयत्नादिकं द्रष्टव्यमस्ति अस्माभिः पूर्वं बहुधा दृष्टमिति कृत्वा अत्र पुनः न उच्यते संज्ञाप्रकरणे अस्ति सन्धिप्रकरणे वाग्घरिः इत्यत्र दृष्टम् ऊकालोज्झरस्व इत्यत्र दृष्टं बहुत्र दृष्टमस्ति पुनः पुनः वक्तव्यस्य आवश्यकता नास्ति किं जातं घना घन घना घन सुबन्धप्रक्रियायां घना घनः तदेव रुद्रमन्त्रे घना घनः क्षोभणः इति आगच्छति मन्त्रः विकल्पेन एतत् अच्युतो नित्यं द्वित्वम् आगागमः द्वित्वे कृते आगागमः एतत् सर्वं विकल्पेन इदानीं द्वित्वं न भवति चेत् एतेषां पञ्चानां धातूनां रूपं किं भवति अचि इति चेत् चरः चलः वदः पतः हनः घनः घनः इति भवति इति मन्ये
चेरि चलि पतिवदीनां वा द्वित्वम् अचि आप्यभ्यासस्य इति वक्तव्यम्। आगागमस्य दीर्घत्व सामर्थ्यात् अभ्यासः ह्रस्वो फलादिशेषः आगागमस्य दीर्घविधान सामर्थ्यात् आ इति आक् इति दीर्घविधान सामर्थ्यात् अभ्यासस्य हलादिशेषः इत्यनेन लोपः पुनः आगागमानन्तरं ह्रस्वः इति एकं सूत्रमस्ति। अभ्यासस्य अचोरस्वस्य इति ह्रस्वश्च न भवति। आगागमं विधाय ह्रस्वः विधीयते चेत् आगागमविधानस्य किं प्रयोजनं? चराचरः चलाचलः वदापतापतः वदावदः हन्तेर्घत्वञ्च घना घनः गत्वम् अभ्यासस्य उत्तरस्य तु अभ्यासाच्च इत्यनेन कुत्वम् घना घनः पाटेर् निलुक् चोक् च दीर्घश्चाभ्यासस्य इति तृतीयं वार्तिकम् अत्र सूत्रे आरभ्यते। पाटेः पाटि पट पटगतौ इति वर्तते। तस्य पठन पठव्यक्तायां वाचिन अत्र पट अल्पप्राणः पट धातोः निचि पाटि इति भवति। पाटेः नाम पाट धातोः अच् प्रत्ययः भवति। एवं नेः लुक् भवति। पट धातोः अभ्यासस्य ऊक् इति आगमः भवति। दीर्घश्च भवति। पुनरेकवारं कथयामि। पट धातोः निच् प्रत्यये पाटि इति भवति। हेतुमति च इति सूत्रेण निचि पाटि। पाटि इति धातोः अच् प्रत्ययः विहितः नन्दिग्रहि पचाद्यच्। अच् प्रत्यये सति द्वित्वं भवति। द्वित्वात् प्राक् नेर्लोपः भवति। नेर्लोपानन्तरं द्वित्वं भवति। द्वित्वे सति अभ्यासस्य उक् इति आगमः भवति इति तस्य दीर्घश्च भवति इति तस्य वार्तिकस्य अर्थः। पाटेर् निलुक् चोक् च दीर्घश्चाभ्यासस्य इति। पाटि रूपं साधयामः। पाटि अच् इति अस्ति। पाटि अच् इति स्थिते अनुबन्धलोपे पाटि अ इति जातम्। इदानीं निलुक् भवति। पाट् अ पाट् अ। इदानीं पट एवं पट पट सत्यं पाटि इति न पटि। अयम् अदन्तः पट इति धातु अदन्तः यथा गणयति इति तद्वत् पठयति पाठयति पठयति। अन्यथा उक्तं मया किञ्चित् एवम् अत्र पट इति अदन्तः धातुः तस्मात् नीच् पट इ। इदानीं नेरण्यति नेरण्यति न अतो लोपः आर्धधातुक उपदेशकाले निच् अर्धधातुकः तदुपदेशकाले यद् अकारान्तमङ्गं पट इति अकारान्तमङ्गं तस्य लोपः स्यात् आर्धधातुके परे इति अकारस्य लोपः पट् इति जातम्। इदानीम् अत उपधायाः इत्यनेन उपधावृद्धौ कर्तव्यायाम् अतो लोपः इति यः लोपः कृतः अकारस्य सः स्थानिवद्भावेन अनीयते। परनिमित्तः निनिमित्तः अजादेशः पट इत्यत्र अकारस्य लोपरूपः आदेशः स्थानिवत् स्यात् अकारवत् स्यात्। स्थानीभूतः यः अच् अकारः ततः पूर्वत्वेन दृष्टस्य पट् इति पकारोत्तरवर्ति अकारस्य वृद्धौ कर्तव्यायाम्। अकारः आगच्छति चेत् उपधायाम् अकारः न भवति। उपधायां टकारः भवति। अतः वृद्धिः न भवति। पटि इति जातम्। तस्मात् अच् पटि अ। पश्यामः पटि अ पटि अ। इदानीं
किं भवति पटि आ निलुक् अनेन वार्तिकेन निलुक् पट् आ द्वित्वं पट् पट् आ अभ्यासस्य दीर्घः पाट् पट् आ एवं अभ्यासस्य ऊक् इति आगमः कित्वात् आद्यन्तोटकितौ इत्यनेन टकारस्य अन्तावयवः पाटू पट् आ पाटूपटः इति पाटेः इत्युक्ते इति लिखितं किमर्थम् इत्युक्ते पटधातोः निचि सति इति अर्थः भवतु इत्येतदर्थः वार्तिके तु सः असिद्धः इति अचः परस्मिन् इति स्थानिवद्भावः न कृतः स्पष्टप्रतिपत्तये इति वक्तव्यम् अवगतम् अन्यथा पटेः इति उच्यते चेत् कदाचित् किं भवति शुद्धधातोः चुरादिण्यन्ताः अनित्याः इति कश्चन पक्षः वर्तते अतः पट् इत्यस्मात् कदाचित् स्यात् तथा न इत्येतदर्थं पाटेः इति वार्तिके लिखितम् हेतुमण्णिच् अपि अस्ति खलु हेतुमति च इत्यपि णिच् विधायकम् अपरमेकं सूत्रमस्ति तस्मादपि णिच् भवितुम् अर्हति खलु इदानीं पाटेः इति उक्तत्वात् पटधातुः चुरादिगणे पठितः तस्यैव ग्रहणं न तु अनित्यण्यन्ताश्चुरादयः इति स्वीकृत्य ण्यन्तानाम् अनित्यत्वात् यः शुद्धः वर्तते पठति इति भवति अनित्यण्यन्ताश्चुरादयः इति तस्य अनित्यत्वे पठति इति भवति तस्य स्वीकारः यदि भवति तर्हि पटेः इति वदेत् तदानीम् इक्ष्टिपो धातुनिर्देशे इत्यनेन इकानिर्देशः कर्तव्यः पतति पटेः निलुक् इति अस्ति अतः निलुक् इति उक्तत्वात् निच्चैव स्वीकर्तव्यः हेतुमन्निच् अपि स्वीकर्तुं शक्यते अत्र तु इदानीं चुरादिणिच् पाटि हेतुमण्णिच् हेतुमति चेत् सूत्रेण णिच् सत्यापपाशरूपवीणातूलश्लोकसैनालोमत्वच वर्मवर्णचूर्णचुरादिभ्यो निच् इति सूत्रेण निच् सः स्वीकर्तव्यः एवञ्च चुरादिणिच् तस्य लोपः भवति तस्यैव लोपः भवति पाटूपटः अग्रे पक्षे चरः पूर्वमुक्तं तद्वार्तिकं न प्रवर्तते चेत् चरः चलः पतः वदः हनः घनः अनः एवं पटः पाटः पाटः इति कथं नेर्लोपः न भवति चेत् नेर्लोपः न भवति तदानीं पटि मया किञ्चित् अन्यथा उक्तं पूर्वोक्तं डिलीट् कर्तव्यम् इदानीं वक्ष्यमाणं शृण्वन्तु पटधातुः तत् निच् स्वार्थे तत्सर्वं त्यजति पटधातुः अदन्तः न शुद्धः पटधातुः पट् निच् पट् इ अतोपदायः वृद्धिः पाटि इदानीं पाटि इति स्थिते किं भवति निलुक् भवति पाट् पाट् अ द्वित्वं पाट् पाट् अ इदानीं अभ्याससंज्ञा भवति पूर्वस्य अभ्याससंज्ञायां ह्रस्वः अभ्यासस्य अचोरस्वः स्यात् पाट् पाट् अ इति आसीत् खलु पाटि पाटि अ इदानीं निलुक् पाट् अ पाटूपटः इत्यत्र कश्चन सन्देहः आसीत् पटधातुः निच् क्रियते पाटी इति जातं चुरादि निच् एव क्रियते पाटी पाटी तस्मात् अच् पचाद्यच् पाटी अ
इदानीं धातोः द्वित्वं कर्तव्यं। अनेन द्वित्वं किं पूर्वं वार्तिकात् तत् अनुवर्तते। चरि चलि पति वदीनां द्वित्वम् इति अनुवर्तते। द्वित्वं जातं। द्वित्वं कस्य भवति? पाठे इत्यत्र एकाद्भागस्य भवति पट् इति। पट् इत्यस्य भवति। पाट् इत्यस्य पाट् पाटि अ। इदानीं पूर्वस्य अभ्याससंज्ञा ह्रस्वः पट् पाटि अ। इदानीम् अनेन वार्तिकेन पाटेर् नीलुक् चोक् च दीर्घश्चाभ्यासस्य इत्यनेन दीर्घः पुनः पाट् इति जातम्। ऊन् ऊक् इति आगमः पाटू पाटि अ। इदानीम् अनेन वार्तिकेनैव नेर्लुक् नेरिणिटि इति लोपः न नेर्लुक् लुकि सति तन्निमित्तीकृत्य णी प्रत्ययं निमित्तीकृत्य या वृद्धिः आगता आसीत् अत उपधायाः इति सापि वृद्धिः अपि निवर्तते। पट् इति जातं पट् अ पाटु पट् अ पाटु पटः। नेरिणिटि इत्यनेन यदि लोपः भवति तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन अनीयते चेत् पुनः तत्र वृद्धिः श्रूयते। अतः लुक् विहितः। अग्रे रात्रेः कृतिविभाषा इति एकं सूत्रमस्ति। चरधातुः रात्रौ चरति। चरधातोः अच् प्रत्ययः पचादिषु अस्ति चरधातुः। रात्रि चर रात्रिचर। रात्रेः कृतिविभाषा कृदन्ते उत्तरपदे परे रात्रेः नुमागमः स्यात् नाम रात्रिशब्दस्य नुमागमः स्यात्। रात्रिचर अस्ति खलु कृदन्त चर इति अतः नुमागमः। रात्रिन् चर नश्चापदान्तस्य झलि अनुस्वारस्य परसवर्णः रात्रिं चरः। इति वा नुम् वा नुम् वा मुम् वा मुम् रात्रिचरः रात्रिञ्चरः राक्षसः इत्यर्थः। विकल्पेन मुम् मुम् भवति चेत् रात्रिञ्चरः न भवति चेत् रात्रिचरः। इगुपधज्ञाप्री किरः कः? इगुपधज्ञाप्री किरः कः? द्विपदं सूत्रम्। इक् उपधायां यस्य सः इगुपधः इगुपधश्च ज्ञाश्च प्रीश्च कीश्च एतेषां समाहारद्वन्द्वः। इगुपधज्ञाप्री किः समाहारद्वन्द्वः। तस्मात् इगुपधज्ञाप्री किरः पंचमे विभक्ति एकवचनम्। इगुपधः लिख बुध क्षिप इति एते धातवः इगुपधाः धातवः। अतः इगुपद इत्यनेन ते च धातवः गृह्यन्ते। ज्ञा इत्युक्ते ज्ञा अवबोधने इति धातुः गृह्यते। प्री इत्यनेन प्री तर्पणे सेवायां च इति कश्चन धातुः वर्तते। सः धातुः गृह्यते प्रीणाति इति ज्ञा विकरणप्रत्ययान्तः अयं धातुः। कृ विक्षेपे इति धातुः वर्तते। तस्य कृत इत्वस्य निर्देशः किरः इति ऋत इद्धातोः इति एकं सूत्रमस्ति। इत्वे कृते रपरः भवति किर् इति प्रकृतिवद् अनुकरणम् इत्यनेन अनुकरणं प्रकृतिवद् भवति। एतेभ्यः धातुभ्यः क इति प्रत्ययः भवति। इगुपधज्ञाप्री किरः कः एभ्यः कस्यात् क्षेपः क्षिपः क्षिपधातुः क्षिपधातोः क्षिप् अयं क्षिपक्षेपणे क्षिपधातुः इगुपदः अतः क प्रत्ययः क्षिप् क लशक्वतद्धिते इत्संज्ञा क्षिप् अ। इदानीं क इत्यस्य सः कित् अयम् अकारः कित् अतः
पुगन्तलघुपधस्य च इति गुणः अत्र प्राप्तः सः गुणः न भवति ज्ञति च इत्यनेन निषिध्यते क्षिप सुबन्तप्रक्रियायां क्षिपः स्त्रीलिङ्गे क्षिप नपुंसकलिङ्गे क्षिप एवमेव लिखः लिख अक्षरविन्यासे इति धातोः क इति प्रत्ययः लिख लिख लिखः एवमेव बुधः बुध अवगमने इति धातु बुध अवबोधने वा अवगमने वा बुध इगुपदः क बुधः ज्ञा धातोः क प्रत्ययः प्रज्ञः अथवा प्रज्ञः इति दत्तं ज्ञः जानाति इति ज्ञः कर्तरिप्रत्ययः ज्ञा अवबोधने इति धातोः क प्रत्ययः अयं कित् ज्ञा आ इति जातम् इदानीम् आतो लोप इति च इति एकं सूत्रमस्ति अजाद्योः किदिटोः परयोः आतो लोपः स्यात् अजादि कित् प्रत्यये परे आदन्तस्य धातोः लोपः भवति ज्ञ ज्ञः सुबन्तप्रक्रियायां ज्ञः प्रीतर्पणे कान्तौ च इति धातुः तस्मात् क प्रत्ययः प्री क प्री आ किं कर्तव्यं कित् अतः गुणः न भवति सार्वधातुकेन गुणः न भवति अचिष्णु धातुभ्रुवां योरियङ्गमौ स्नु प्रत्ययान्तस्य धातोः इवर्णो वर्णान्तस्य च इयङ्गमस्तः अजादौ प्रत्यये परे अत्र अजादि प्रत्ययः परे अस्ति अतः प्रि इत्यस्य इयङ् इति आदेशः प्रिय प्रिया प्रियः कृ विक्षेपेति धातोः क प्रत्ययः रूत इद्धातोः रुवर्णान्तस्य धातोः इत् स्यात् प्रत्यये परे प्रत्ययपरकत्वमस्ति एतादृशप्रत्ययः एव इति नास्ति प्रत्ययसामान्यः कृ इत्यत्र इत्त्वं धातुः स च उरण्रपरः इति सूत्रेण रपरः सन् प्रवर्तते किर् इति जातं किर् किरः एवमेव गृनिगरणे धातुः न भवति सूत्रे ये धातवः निर्दिष्टाः तेषामेव क प्रत्ययः इगुपधज्ञाप्री गिरहकः एभ्यः कस्यात् लिखः बुधः कृशः कृश धातुः ज्ञायते इगुपदः अस्ति कृशः ज्ञः प्रियः किरः वासरूपविधिना नुल्त्रचावपि इगुपदविषये उच्यते क्षेप्ता तदेव दत्तं खलु क्षिपधातु इगुपदः क प्रत्ययः भवति क्षिपः इति जातम् इदानीं क प्रत्ययस्य तव्यत् इति प्रत्ययस्य सारूप्यं नास्ति वैरूप्यमस्ति खलु अतः वासरूपो स्त्रियाम् इत्यनेन विकल्पेन बाध्यबाधकभावः त्रच्छ तव्यत् किमपि वा भवतु क्षिप त्रच्छ कर्तरि भवतु चिन्ता नास्ति किन्तु प्रत्ययसारूप्यं न भवेत् तावदेव एतदपि कर्तरि एव खलु त्रच्छ क्षेप्ता क्षिपति इति क्षेप्ता क्षिपति इति क्षिपः क्षिपः क्षेप्तव्यं तत् कर्तरि कर्मणि भावे तद्विषयेन प्रत्ययसारूप्यं न भवेत् एवमेव क्षेपकः आतश्चोपसर्गे आतः च उपसर्गे उपसर्गे इति सप्तमे अस्ति अतः अत्र तत्रोपपदं सप्तमे स्थम् इति परिभाषायाः उपस्थितिः भवति उपसर्गे इति सप्तमे अस्ति अतः उपपदे इति वक्तव्यम् उपसर्गे उपपदे आतः च उपसर्गे आतः इति पञ्चमी धातोः इति अधिक्रियते आतः इति धातोः इत्यस्य विशेषणं विशेषणत्वात् तदन्तविधिः आदन्तात् धातोः उपसर्गे उपपदे कस्यात् आदन्तात् धातोः उपसर्गे उपपदे आदन्तात् धातोः कस्यात् सुग्लः ग्लै मलै हर्षक्षये इति कश्चन धातुः ग्लै धातु ग्लै
इदानीम् आदे च उपदेशे अशीति इति एकं सूत्रमस्ति। उपदेशे एजन्तस्य धातोः ग्लै उपदेशे एजन्तः खलु एजन्तस्य धातोः आत्वं स्यात् न तु शित्। शित् प्रत्ययः परे नास्ति चेत् तत्र शित् प्रत्ययः न कित् प्रत्ययः अयम् अतः आत्वं भवति। ग्ला अ सु ग्ला अ सु इति उपसर्गः उपपदे अस्ति। ग्ला इति आदन्तः धातुः अस्ति। क इति प्रत्ययः आतो लोपेटि च अजादि प्रत्ययपरे आदन्तात् धातोः लोपस्य अलोन्त्यस्य इति अन्त्यस्य आकारस्य लोपः। सु ग्ल आ सुग्ला सुग्ला। एवमेव प्रज्ञः दत्तं वा? प्रज्ञः प्रजानाति ज्ञा अवबोधने इति धातुः। केवल ज्ञाधातोस्तु पूर्वसूत्रेण क युगपदज्ञाप्री किरः कः। उपसर्गे उपपदे ज्ञाधातोस्तु आतश्चोपसर्गे इत्यनेन प्रज्ञः। आतश्चोपसर्गे कस्यात् स्याद्यथाश्रसंसृवतेन अवसावह्रल्यश्लिशश्वसश्च इति एकं सूत्रम् अचिरात् वयं पठामः। स्याद् इति वर्तते तत्र स्या आद् इति छेदः आदन्तात् धातोः किं भवति न प्रत्ययः भवति। अवगतम्? आदन्तात् धातोः न प्रत्ययः तेन सूत्रेण प्राप्तः। तेन न प्रत्यये प्राप्ते इदं सूत्रं तदपवादतया आरब्धम्। उपसर्गे उपपदे आदन्तात् धातोस्तु का भवति। केवल शुद्ध धातोस्तु आदन्तात् तो न भवति तेन सूत्रेण। उपसर्गः उपपदे अस्ति चेत् का, शुद्ध धातुश्चेत् न। शाद्विदास्र इति न प्रत्यये प्राप्ते तदपवादतया उपसर्गे उपपदे अनेन सूत्रेण क प्रत्ययः आरभ्यते। सुग्लः प्रज्ञः पाघ्राद्माध्येर्दृशः पाघ्राद्माध्येर्दृशः शः इति पदच्छेदः द्विपदं सूत्रम्। पाघ्राद्माध्येर्दृशः इति पंचमे विभक्ति एकवचनं, शः इति प्रथमा विभक्ति एकवचनम्। अनेन सूत्रेण श इति प्रत्ययः विधीयते। पाश्च घ्राश्च धमाश्च धेट्च दृश्च एतेषां समाहारद्वन्द्वः पाघ्राद्माध्येट् द्रश् द्रक् इत्यपि वक्तुं शक्नुमः। तस्मात् दृशः किं भवति? श इति प्रत्ययः भवति। धातोः इति अधिक्रियते। पाघ्राद्माध्येर्दृशः धातोः श स्यात् एभ्यः श स्यात्। एकैकम् उदाहरणं द्रष्टव्यं। पिबति कर्तरि पिबति इति विग्रहे पिबः पादातु अनेन सूत्रेण श प्रत्ययः। श लशक्वतद्धिते शकारस्य इत्संज्ञा अ इति अवशिष्यते। पा अ शु इत्यस्य सह शित् अयम् अकारः शित् अतः तिंशित् सार्वधातुकम् इत्यनेन तस्य सार्वधातुकसंज्ञा। कर्तरि शप् इति एकं सूत्रमस्ति। कर्तृर्थे सार्वधातुके परे धातोः शप् स्यात्। श कर्तृर्थे सार्वधातुकः खलु। कर्तृर्थे सार्वधातुके श प्रत्यये परे धातोः शप् इति विकरणप्रत्ययः भवति। किमस्ति? पा शप् आ पकारस्य हलन्त्यं शकारस्य लशक्वतद्धिते पा अ अ। इदानीं पाघ्राद्मास्थाम्नादान् दृश्यत्ति शत्ति सदसदां शदसदां पिबजिग्रदमतिष्ठमनेच्छश्च दौशीयसीदाः इति एकं सूत्रमस्ति। पादीनां पिबादयः स्युः शिति शप् शित् प्रत्ययः खलु। अतः तादृश शित् प्रत्यये परे
पा इत्यस्य नाम पा घ्रा धमा स्थाम ना दान् इत्येतेषां क्रमशः पिबजिग्रदमतिष्ठमनेच्छ इति एवम् आदेशाः भवन्ति। पा इत्यस्य पिब इति आदेशः। पिबिरदन्तः अदन्तः पिब् इति अनेकः पा इति सम्पूर्णस्य स्थाने भवति अनेकः षट्सर्वस्य इति सूत्रेण पिब आ अ अतो गुण इत्यनेन पदवत् पिब अ पिब कृदन्तत्वात् प्रातिपदिकसंज्ञायां सुदुत्पत्तौ लुप्ते विसर्गे पिबः। पा इत्यस्य सिद्धं घ्रा घ्रा गन्धोपादाने क्रियते खलु तत् गन्धोपादाने घ्रा घ्रा श अयं धातुः भ्वादिगणे पठितः श षित् सार्वधातुकः कर्तरि शप् कर्तृत्वे सार्वधातुके धातुः शप् स्यात् घ्रा शप् अ घ्रा अ पाग्राद्मास्थां नादान् दृश्यति सत्ति शतसदां पिब जिघ्रा जिघ्र इति आदेशः जिघ्रा अ अतो गुणे पुनः अतो गुणे सुबन्तप्रक्रियायां जिघ्रः जिघ्रति इति जिघ्रः पिबति इति पिबति पाघ्रा धमा धमा श धमा अयमपि भ्वादिगणे अस्ति धमा शब्दाग्निसंयोगयोः इति धातुः धमा अ धमा शप् अ धमा अ अत्र पाग्राध्मा इत्यनेन पिबजिग्रधमा इति आदेशः धम अ धमः पिबः जिग्रः धमः धयः धेट् पाने इति धातुः तस्मात् श प्रत्ययः धे अ आदे च उपदेशे अशीति अत्र आत्वं न भवति उपदेशे एजन्तस्य धातोः आत्वं स्यात् न तु शिति इति उक्तं प्रकृते शित् अस्ति अतः किम् आत्वं न भवति एचोयवायालः किं जातं धय आ अत्रापि वादिगणे पठितः शप् धय अ धयः धयः अवगतं स्त्रीलिङ्गे धया अवगतं स्तनन्धयी कन्या इति वर्तते एतद्विषये किञ्चित् इदानीं वक्तव्यम् स्तनं धयति या सा स्तनन्धया सा स्तनन्दयी इति काष्ककारः कथयति कुतः स्तन इति उपपदे नासिकास्तनयोर्ध्माद्धेटोः नासिकास्तनयोः धमाधेटोः स्तन इति शब्दे उपपदे धेट् धातोः खश् इति प्रत्ययः भवति स्तनन्धयति इति स्तनन्धयि स्तनन्धयः स्तनन्धया स्तन धय नाम धेट् इत्यस्य कश् प्रत्ययः अनुबन्धलोपे किं भवति आ इति भवति स्तन धे आ एचोयवायावः स्तन धया अयं खश् खित् खित् प्रत्ययान्तः शब्दः अतः किं भवति खित्यनव्ययस्य इति एकं सूत्रमस्ति खिदन्ते उत्तरपदे परे अजन्तस्य अङ्गस्य मुमागमः स्यात् अनुस्वारः परसवर्णः स्तनन्धयः स्त्रीत्वयोक्षायां स्तनन्धयी इति सः कथयति कः हरदत्तः कुतः धेट् टित् खलु टिड्ढाणे इत्यनेनेपि स्तनन्धयी इति तद्वत् अत्र इदानीं धयः इति रूपम् अस्माभिः साधितम् अत्रापि धेट् टित् खलु अत्रापि ङीप् भवतु धयि इति भवतु धया इति कुतः उच्यते इति चेत्
सः काशिकाकारः कथयति धेटोऽन्यत्र खशोऽन्यत्र न इष्यते। टिड्डाणे इति ङेप् खशः अन्यत्र, खश् प्रत्यय अतिरिक्ते प्रत्यये परे किं नश्यते? टिड्डाणे इति ङीप् नश्यते। अतः स्तनन्धयि इति भवति। तत् खश् धया इति केवलशब्दे तु न भवति, खशो अन्यः जातः, खशो अन्यत्र नश्यते इति काशिकाकारः। एतत्तु भाष्ये न दृश्यते इति शेखरकारः दीक्षितश्च। तत्र किं टिड्डाणे इत्यनेन ङीप् वक्तव्यश्चेत् तिद्यो अकारः इति उक्तम्। तिदन्तं यद् अदन्तम् इति उक्तम्। टिड्डाणे इति सूत्रार्थः एवमस्ति। इदानीं यत् टित् तत् अदन्तं न, धयः इत्यत्र धेट् इति टित् तत् अदन्तं न, यद् अदन्तं धय इति अदन्तं तत् किं न? टित् न। एवमेव स्तनन्दय इत्यत्रापि तथैव, यत् टित् तत् न अदन्तं, यत् अदन्तं तत् न टित्। अतः स्तनन्धयी इत्यपि न भवति। यदि स्तनन्धयी इति शब्दः अस्ति तर्हि षड्गौरादिभ्यश्च इति सूत्रे गौरादिगणे सः कल्पनीयः इति शेखरकारः कथयति। नागेशे अवगतं? यदि अस्ति नाम तावत्पर्यन्तं नागेशेन अन्वेषणं कृतं तत्र न लब्धं। गौरादिराकृतिगणः आकृत्या गण्यते। तादृशशब्दाः अत्र न पठिताः, अन्यत्र दृष्टाः चेत् ते च शब्दाः अस्माभिः तत्र पठित्वा तस्य साधुत्वम् अस्माभिरेव वक्तव्यं, वैयाकरणैरेव वक्तव्यम् इति ज्ञायते। पठतु। पिबतीति पिबः, जिघ्रतीति जिघ्रः, धमः, धयः, धया कन्या, धेटष्टित्वात् स्तनन्धयी इति खशि इव खशि ङेप् प्राप्तः टिड्डाणे इति सूत्रेण। खशोऽन्यत्र नैष्यते इति हरदत्तः। हरदत्तस्य मते स्तनन्धयी इत्येव रूपम्, अन्येषां मते न भवति। हरदत्तः इत्यनेन दीक्षितस्य अरुचिः। नागेशः शेखरे साक्षात् तदुक्तवान्, कुतः न भवति इति तद्रूपम्। पश्यति इति पश्यः, दृशिर्प्रेक्षणे इति धातुः। दृश्य पाग्राद्मादेर् दृशः श आ दृशिर् अयं वादिगणे पठितः, अतः शप् दृश्य शप् आ दृश्य आ इदानीं पश्य इति आदेशः पाग्राद्मा इत्यनेन। पश्य अतो गुणे पश्यः। दृश्य पश्यति इति पश्यः। दृश्यते इति पश्यः न भवति। दृश्यते इति दृश्यते इत्येव, द्रष्टव्यम् इति भवितुम् अर्हति। घ्रस्संज्ञायां न। इदानीं किमुक्तं? पाघ्रा इति अस्ति खलु, घ्राधातोः शपि जिघ्रः इति उक्तम्। इदानीं संज्ञायां गम्यमानायां घ्राधातोः शप् न भवति, किन्तु का प्रत्ययः भवति। ज्ञायते? कुतः? व्याघ्रादिभिः सामान्य प्रयोगे इति पाणिनेः एकं सूत्रमस्ति समासप्रकरणे। व्याघ्रादिभिः सामान्य प्रयोगे, सामान्य अप्रयोगे सुबन्तं व्याघ्रादिभिः सह समस्यते। पुरुषः व्याघ्र इव, पुरुषव्याघ्रः इति उदाहरणं च साधितं खलु। इदानीं व्याघ्र संज्ञा, प्राणिविशेषस्य संज्ञा व्याघ्रः इति। वि आम् उपसर्गपूर्वक घ्राधातुः वर्तते खलु। यदि संज्ञायामपि श इति स्यात् तर्हि व्याजिघ्रः इति पाणिनिः वदेत्। व्याजिघ्रादिभिः सामान्य प्रयोगे इति सूत्रं कर्तव्यमासीत्।
किन्तु तत्र संज्ञा अस्ति पाणिनिः जिघ्र इति आदेशं न कृतवान् शप्रत्ययं न कृतवान् तेन किं ज्ञायते संज्ञायां शप्रत्ययः न भवति तेन आतश्चोपसर्गे इत्यनेन किं का प्रत्यये वि आ घ्र आतोलोपेटि च व्याघ्र खलु व्याघ्र घ्रसंज्ञायां न व्याघ्रादिभिः सामान्या प्रयोगे इति निर्देशात् पाणिनेः निर्देशात् सूत्रनिर्देशात् अनुपसर्गा लिंप विंद धारि पारि वेद्यु देजि चेति साति साहिभ्यश्च अनुपसर्गात् पंचमी विभक्ति एकवचनं द्विपदं सूत्रं लिंप विंद धारि पारि वेद्यु देजि चेति साति साहिभ्यश्च पंचमी विभक्ति बहुवचनं अनुपसर्गात् लिंपश्च विंदश्च धारिश्च पारिश्च धारि पारि वेदिश्च उदेजिश्च उदेजि चेतिश्च सातिश्च साहिश्च नव सन्ति वा उपसर्ग नव सन्ति अनुपसर्गात् न उपसर्गः अनुपसर्गः तस्मात् अनुपसर्गात् अनुपसर्गात् धातोः अनुपसर्गात् एतेभ्यः धातुभ्यः शस्यात् ज्ञायते तत्र लिम्प इत्यनेन लिपदाहे इति धातुः स्वीक्रियते विंद इत्यनेन विदिर्लाभे इति धातुः स्वीक्रियते एतयोः द्वयोः कृतनुमोः निर्देशः मुचादिगणे एतौ धातुः भवतः मुचादि इति कश्चन गणः मुचादिगणः तुदादिगणे अस्ति तुदादिगणे अन्ते केचन धातवः मुचन्द्रमोक्षणे इति आरभ्य पठिताः सन्ति तत्र एतेपि धातवः अन्तर्भवन्ति अतः शेमुचादीनाम् इति एकं सूत्रमस्ति मुचादिगणे ये धातवः सन्ति तेषां नुम् इति आगमः भवति किं जातं लिप् धातु नुम् लिम्प एवमेव विद् विन्द अनुपसर्गा लुम्प विन्द इति जातं धारि धृ धारणे धृङ् अवस्थाने इति एतयोः द्वयोः धातोः निजन्तयोः ग्रहणं धारि इति भवति निज् धृ निच् अचोन्यणिते धार ये धारि लिम्पविन्द धारि पारि पृ धातु जुहोत्यादिगणे वर्तते तस्य हेतुमन्निच् पारि इति भवति लिम्पविन्द धारि पारि वेदि विद् धातुः निच् चुरादिगणे पठितः विद् धातुः किं वेदि लिम्प विन्द धारि पारि वेदि उदेजि उदिति उपसर्गपूर्वक एज्ड कंपने इति धातु एज्ड कंपने उदेजि उदेजि निच् तत्र अनुपसर्गादिति प्राप्तम् अतः उपसर्गपूर्वकात् सूत्रे ग्रहणात् भवति अनुपसर्गादित्यनेन निषेधः प्राप्तः निषेधे प्राप्ते सूत्रेव उत् इति उपसर्गः योजितः अतः भवति अनुपसर्ग लिम्प विन्द धारि पारि वेदि उदेजि चेति चिति संज्ञाने चोरादिगणे अस्ति चेति साति साहिभ्यश्च साति अयमपि निच् साहि शहमर्षणे निच् साहि इत्येतेभ्यः धातुभ्यः किं भवति श इति प्रत्ययः भवति एकैकम् उदाहरणं पश्यामः किं जातं अनुपसर्ग लिम्प लिम्पते इति लिम्पः
ज्ञायते खलु लिम्प् श कर्तरि शप् प्राप्तः अयं धातुः तुदादिगणे अस्ति इति कृत्वा शपं बाधित्वा तुदादिभ्यः शः इत्यनेन शविकरणप्रत्ययः लिम्प् श अ लिम्प् अ लिम्पः एवमेव विन्दः लिम्प विन्द धारि धारयः धारि श धारि अ किं कर्तव्यं धारि अ कर्तरि शप् धारि खलु निच् खलु धारि शप् इदानीं धारि अ कर्तरि शप् धारि अ धारे अ धारयि अ धारयः धारयः इति धारिः धारि धारयः न धारयति इति धारयः ज्ञायते धारि श धारि अ श इति सार्वधातुक संज्ञा अस्ति खलु श इत्यस्य सार्वधातुके शप् सार्वधातुके कर्तरि शप् कर्तरि शप् इदानीम् अनुबन्धलोपे धारि अ शप् पुनः सार्वधातुकः सार्वधातुक अर्धधातुकयोः इत्यनेन गुणः धारे अ यचोयवायावः धारयि अ धारय अ अतो गुणे धारय धारय लिम्प विन्द धारि पारि पृ पालनपूर्णयो तस्मात् निच् अचोनिणिति पार् इ पारि ततः अनेन सूत्रेण श पारि अ कर्तरि शप् पारि अ पारे अ पारय अ पारय अ पारय पारय लिम्पः विन्दः धारयः पारयः उदेजयः उदेजयः दारि पारि किम् अनुपसर्ग लिम्प विन्द धारि पारि वेद वेदयः विदुधातु वेदि निच् वेदि वेदि अ वेदि अ वेदे अ वेदयः लिम्पः विन्दः धारयः पारयः वेदयः उदेजयः उदिति उपसर्गपूर्वक एजुर् कम्पने केवल एजुर् कम्पने चेत् उदेजयः इति न भवति श न भवति उद् एजि अ उद् एजि अ उदेजयः लिम्प विन्द धारयः पारयः वेदयः उदेजयः सात चेतयः चिति संज्ञाने चिति आ चित् आ निच् चित् ई चेति खलु चिति संज्ञाने धातुः चित् इति भवति तस्मात् निच् पुगन्त इत्यनेन गुणः चेत् इ चेति अनेन सूत्रेण श चेति आ चेते आ चेतय आ चेतय ज्ञायते चेतय सातिः साति सातयः सातिः इत्येव नास्ति सातयः साति इति धातुः तस्मात् श सातयः सातयाः बहुवचनं सातिः साति सातयः न सातयः एवम् अत्र कश्चन विचारः अस्ति क्रमशः पश्यामः सातयः अग्रे शः मर्षणे साहयः खलु सह निच् साह इ साहि साहि अ साहि श साहि अ साहि अ साहे अ साहय अ साहय शाद अनुपसर्गा लिम्प विन्द धारि पारि वेद्यु देज चेति साति साहिभ्यश्च शस्यात् लिम्पः विन्दः धारयः पारयः वेदयः
उदेजयः सातयः चेतयः सातयः साहयः सातिः सुखार्थः सातिः सुखार्थः ज्ञायते वा नाम साति इति धातुः सुखे अर्थे वर्तते कुतः एतद् वक्तव्यस्य आवश्यकता का अत्र यथा अन्ये धातवः धातुपाठे पठिताः सन्ति तद्वत् अयं धातुः धातुपाठे नास्ति सौत्रो धातुः इति कथ्यते पाणिनिना धातुपाठे धातुः न पठितः अथवा पठितः स्यात् इदानीन्तन अथवा ग्रन्थकर्तॄणां कालसमये ग्रन्थकरणसमये सः लुप्तः स्यात् तदपि वक्तुं शक्यते भाष्यकाराणां काले तदपि वक्तुं शक्यते धातुपाठे न लब्धः सूत्रे लभ्यते चेत् तादृशधातोः सौत्रो धातुः इति नाम वर्तते सौत्रः हेतुमण्यच् नाम अनेन सूत्रेण निच्चन केन चुरादिनिच्चन सत्यापपाश इत्यादि सूत्रेण निच्चन हेतुमति च इति सूत्रेण निच्चन सातयः पिपपि वासरूपो स्त्रियः इदानीम् अनेन श प्रत्ययः भवति चेत् सातयः कः धातुः सतिः खलु सतिः वा सातिः वा पूर्वं सातिः सुकार्थः इति उक्तं खलु सातिः सुकार्थः नाम सत् इति धातुः सात्सु परमात्मा इति अस्ति वा सात् इति धातुः तस्मात् क्विप् प्रत्ययः क्विप् श प्रत्ययद्वयमस्ति द्वयोः सारूप्यं नास्ति अतः वासरूपो स्त्रियाम् असरूपः अपवादप्रत्ययः उत्सर्गस्य बाधको वा स्यात् विकल्पेन बाध्यबाधकः भावः ज्ञायते सात् क्विप् क्विप् सर्वलोप अथवा साति इत्येव स्वीकरोतु निश्चय निजन्तात् क्विप् नेरण्यति अनिडादो अर्धधातुके परे नेर्लोपः स्यात् इति निलोपः सात् ज्ञायते सात् परमात्मा सात् सातो सातः सातं सातो सातः साता साभ्याम् एवं भवति शब्दः सात् इत्युक्ते परमात्मा प्रयोजनं तत्रैव खलु वेदान्तदिशा तत् परमात्मने एव सुखं लभ्यते एतत् सर्वं लौकिकम् अस्माभिः धनं स्वीक्रियते भुज्यते पायसं भुज्यते एतत् लौकिकं सुखम् अध्यात्मे सुखम् इत्युक्ते तत् पारलौकिकं सुखं शास्त्रे सर्वत्र सुखम् इत्युक्ते पारलौकिकसुखम् इत्येव अर्थः तत् परमात्मने भवति अतः सात् परमात्मा सात्वन्तो भक्ताः सात् अस्य अस्ति अथवा सात् एतेषु येषाम् अस्ति इति नाम परमात्मने भक्तिः साति भक्तिः अस्ति इति विग्रहे सात् इत्यस्मात् तदस्यास्त्यस्मिन् इति मतुप् इत्यनेन मतुप् प्रत्ययः सात् मत् इदानीं मादुपदायाश्च मतोर्वयवादिभ्यः इत्यनेन मकारस्य वकारः सात् वत् सात् वत् सात्वत् इति स्थिते तसौ मत्वर्थे यद्यपि वत् इति हलादिप्रत्ययः स्वादिष्व सर्वनामस्थाने इत्यनेन पूर्वस्य पदसंज्ञा प्राप्ता पदसंज्ञायां जष्ट्वं च प्राप्नोति तकारस्य जष्ट्वं दकारः प्राप्ते तसौ मत्वर्थे इति एकं सूत्रमस्ति तकार सकार सकार तकारान्तस्य सकारान्तस्य मत्वर्ते परे किं भवति भसंज्ञा भवति आकडारादेका संज्ञा भसंज्ञा अस्ति चेत् पदसंज्ञा न भवति पदसंज्ञा अस्ति चेत् भसंज्ञा न भवति प्रकृते भसंज्ञा अस्ति अतः जष्ट्वं न किं जातं सात्वन् सात्वन्तः भक्ताः सात्वान् सात्वन्तो सात्वन्तः
धनवान् धनवन्तो धनवन्तः कुत्र वद सात्वन्तो भक्ताः शहमर्षणे चुरादिः साहि इति भवति धात्वादेशः सः शः इति आसीत् इदानीं सः इति जातं निचि अतोपदायाः साहि हेतुमन्यन्तो वा शहमर्षणे हेतुमति चैत्यनेन वा निच् साहयः साहि साहयः अनुपसर्जनात् किम् अनुपसर्गात् किम् अनुपसर्गा लुम्पविन्द इति सूत्रे अनुपसर्गात् इति नास्ति चेत् इदानीम् उपसर्गपूर्वपदादपि एतेभ्यः शप्रत्ययः स्यात् तन्न इष्यते अतः अनुपसर्गात् इति उक्तम् प्रलिपः प्रलिपः प्र इति उपसर्गपूर्वक किं लिपदाहे खलु लिपदाहे इति धातुः प्रलिप इति अस्ति इदानीं प्रलिप अत्रापि शप्रत्ययः स्यात् प्रलिम्पः इति स्यात् निलिम्पः निलिम्पाः देवताः इत्यर्थः स्यात् तन्मा भवतु इत्यर्थम् अनुपसर्गात् इति उक्तम् अतः उपसर्गे उपपदे तु लिप् खलु युगपधज्ञाप्लीकिरः कः इत्यनेन क प्रलिप क प्रलिप प्रलिपः निलिपः ज्ञायते अत्र नुमागमः न भवति नुमागमस्य निमित्तमस्ति षित् शेमुचादीनां शे परे अत्र शे नास्ति क अस्ति अतः नुम् न भवति प्रलिपः इदानीम् एकं वार्तिकं नौलिम्पेर्वाच्यः नीति उपसर्गात् लिप् धातोः नुम किं शप्रत्ययः भवति इति वक्तव्यम् अनुपसर्गात् इत्युक्ते सर्वेषु उपसर्गेषु उपपदेषु एतेभ्यः धातुभ्यः शप्रत्ययः न प्राप्तः नीति उपसर्गे उपपदे लिप् धातोः श न प्राप्तः अत्र इष्यते अतः वार्तिकमारब्धं नौलिम्पेर्वाच्यः नीति उपपदे लिप् धातोः शप्रत्ययः भवति इति वक्तव्यं भवति चेत् निलिम्प निलिम्पा निलिम्पाः देवाः अत्र स्थले श्रोत्रारन्ते च निर्गुण्यर्महर्षिविदः दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजेते तराम्